यज्ञेन प्रथमाप्यार्थे कौण्डिन्यगोत्रोद्भवाय वाडपल्लि अच्युतनामधेयस्य यजमानस्य पुत्रस्य सकल विद्या अनुग्रह फलसिद्ध्यर्थे CA final exam अनुग्रह फलसिद्ध्यर्थे कुरुनुल्ल गोत्रोद्भवाय ఉండవల్లి లాస్య నామధేయస్య లాస్య శ్రీ నామధేయస్య గగన శ్రీ సాన్విక నామధేయస్య సంపూర్ణ విద్యా అనుగ్రహ ఫలసిద్ధ్యర్థే పవనిపల్ల గోత్రోద్భవాయ భార్గవరామ్ చౌదరి నామధేయస్య కార్తీక్ సాయి నామధేయస్య చక్కటి చదువు అనుగ్రహ ఫలసిద్ధ్యర్థే పవనిపల్ల గోత్రోద్భవాయ భార్గవరామ్ చౌదరి నామధేయస్య కార్తీక్ సాయి నామధేయస్య ఉద్యోగ అదేవిధంగా విద్యా అనుగ్రహ ఫలసిద్ధ్యర్థే తులిశెట్ల గోత్రోద్భవాయ వినోద్ కుమార్ డి నామధేయస్య అస్య శ్రీ సహ కుటుంబస్య సంపూర్ణ ఆరోగ్య సిద్ధ్యర్థం ప్రస్థానస బ్రహ్మర్షి గోత్రోద్భవాయ దేవర్ష అమలోజు నామధేయస్య సిఏ ఎగ్జామ్ సక్సెస్ఫుల్ కావడానికి దక్షిణామూర్తి అనుగ్రహ ఫల సిద్ధ్యర్థం కౌండిన్య గోత్రోద్భవాయ చంద్రశేఖర్ ఉమాలత నామధేయస్య నాగ ఆశ్రిత నామధేయస్య ఈశాన్ నందన్ నామధేయస్య దక్షిణామూర్తి అనుగ్రహ ఫల సిద్ధ్యర్థే పౌర్విత సగోత్రోద్భవాయ సాయి షణ్ముఖ అక్షిత నామధేయస్య అవంతిక కేసరి నామధేయస్య యజమానస్య సంపూర్ణ విద్యా అనుగ్రహ ఫల సిద్ధ్యర్థే ఇంటర్ ఉన్నత విద్యా అనుగ్రహ ఫల సిద్ధ్యర్థే ఇంజనీరింగ్ అనుగ్రహ ఇంజనీరింగ్ చక్కగా చదువుకోవాలని అనుగ్రహ ఫల సిద్ధ్యర్థే సాయిరామ్ వికాస్ నామధేయస్య అస్య శ్రీ యజమానస్య ఎఫ్ఎంజిఈ ఎగ్జామ్ పాస్ సిద్ధ్యర్థం పేపల గోత్రోద్భవాయ సాయి ప్రియ నామధేయస్య చక్కటి చదువు అనుగ్రహ ఫల సిద్ధ్యర్థే తులిశెట్ల గోత్రోద్భవాయ హరిదస గోత్రోద్భవాయ అన్నపంతుల సాయి ప్రజ్ఞ నామధేయస్య చక్కటి చదువు సిద్ధ్యర్థం మేధా దక్షిణామూర్తి అనుగ్రహ ఫల సిద్ధ్యర్థే తులిశెట్ల గోత్రోద్భవాయ వినోద్ కుమార్ నామధేయస్య దక్షిణామూర్తి అనుగ్రహ ఫల సిద్ధ్యర్థే నాగుల గోత్రోద్భవాయ రమణ శివ అజయ్ కుమార్ నామధేయస్య లక్ష్మీ సునీత నామధేయస్య లంకా మహేశ్వరి నామధేయస్య యజమానస్య దక్షిణామూర్తి అనుగ్రహ ఫల సిద్ధ్యర్థే నాగుల గోత్రోద్భవాయ ప్రణవ్ నల్ల నామధేయస్య ధీరజ్ నల్ల నామధేయస్య యజమానస్య ఉద్యోగ చక్కటి విద్యా అనుగ్రహ ఫల సిద్ధ్యర్థే శాండిల్యస గోత్రోద్భవాయ జి మల్యద్రి సాయి విహాన్ నామధేయస్య చక్కటి జ్ఞాపక శక్తి అనుగ్రహ ఫల సిద్ధ్యర్థం చాలా బాగా అద్భుతంగా చదువు వీరికి రావాలని ఉన్నత స్థితిలో ఉండాలని జనాలకు మంచి చేసేటువంటి అనుగ్రహము మీకు ఎల్లవేళలా మేధా దక్షిణామూర్తి అనుగ్రహం ఉండాలని చెప్పి మనస్ఫూర్తిగా కూడా కోరుకుంటూ మరి అస్య శ్రీ యజమానస్య సకుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థే మనోవాంఛ అభీష్ట ఫల సిద్ధ్యర్థే మేధా దక్షిణామూర్తి కృపా కటాక్ష అనుగ్రహ ఫల సిద్ధ్యర్థే యథాశక్తి ఇది విశేష దక్షిణామూర్తి పూజే వినియోగ. ఆదౌ నివిఘ్నేన ప్రథమాప్యార్థే కలశారాధనం కృత్వా ఓం కలశస్య ముఖే విష్ణుః కంఠే రుద్రసమాశ్రితాः మూలే తత్రాస్థితో బ్రహ్మ मध्ये మాతృనాస్థితాः కుక్షౌ తు సాగర సర్వే సప్తద్వీపవసుంధర ఋగ్వేదో యజుర్వేదో సామవేదో హి ధర్మణः అన్యే చ సహితాः సర్వే కలశాంత సమాశ్రితాः గంగే చ యమునే చైవ గోదావరి సరస్వతి నర్మదా సింధు కావేరీ జలే యస్మిన్ సన్నిధిం కురు ఆయాంత కలశ పూజార్థం దురితక్షయకారకాः కలశోదకేన పూజా ద్రవ్యాన్ని సంప్రోక్ష దేవమాత్మానం చ సంప్రోక్ష అపవిత్రః పవిత్రో వా సర్వావస్థాంగతోపివః యస్మరేత పుండరీకాక్ష స బాహ్యాంతర శుచిః పుండరీకాక్ష పుండరీకాక్ష పుండరీకాక్షాయ నమః సర్వం శుచిః తదంగత్వేన ఓం ఘనానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రాహ్మణస్పద ఆనశృణ్వన్నోతిభిः సీదసాదనం మహాగణాధిపతయే నమః. ప్రార్థనాపూర్వక నమస్కారం సమర్పయామి. ధ్యాయామి ధ్యానం ఆవాహనం సమర్పయామి. ఆసనార్థ అక్షతాన్ సమర్పయామి. మహాగణాధిపతయే నమః. పాదయోః పాద్యం పాద్యం సమర్పయామి. మహాగణాధిపతయే నమః. హస్తేష్వర్గవర్గం సమర్పయామి. మహాగణాధిపతయే నమః. పాదయోః పాద్యం హస్తేష్వర్గం సమర్పయామి. ఉపచారిక స్నానం. ओम आपो इष्टामयो भुवः स्थान ऊर्जसाधन महेरणाय चक्षसे यो शिवधमोरस्य भजदेहनः उषधीर्वमातरः तस्माः अरङ्गमं क्षया जन्मता आपो जनयता शनः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्थलम्बोदराय कदन्ताय विघ्नविनाशिने शिवदूताय श्रीवरदमूर्तये नमो नमः। स्नानानन्तरेण वस्त्रोपवस्त्रार्थ अक्षतान् समर्पयामि, यज्ञोपवीतार्थ अक्षतान् समर्पयामि, अलङ्करणार्थे गन्धान् धारयामि, हरिद्रादि कुङ्कुमादि विलेपनं समर्पयामि, गिरिपुष्पैः पूजयामि। ॐ सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णिकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूमकेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, गजाननाय नमः, वक्रतुण्डाय नमः, हेरम्बाय नमः, स्कन्दपूर्वजाय नमः, सर्वसिद्धिप्रदायकाय नमः। ॐ श्रीमहागणाधिपतिदेवताभ्य इदं नमः। वरदनं विष्णुं विश्वनं चतुर्भुजं प्रसन्नवदनं ध्यायेतु सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितयस्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। लक्ष्मीनारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, वाणीहिरण्यगर्भाभ्यां नमः, ऋषिपुरन्दराभ्यां नमः, अरुन्धतीवशिष्टाभ्यां नमः, श्रीसीतारामाभ्यां नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। ఆచమ్య నేత్రాచమ్య అందరూ కూడా చూసేటువంటి వారందరూ కూడా మనసులో దత్తాత్రేయాయ ఇదన్నమమ లేదా మేధా దక్షిణామూర్తయే ఇదన్నమమ అనేటువంటి మంత్రాన్ని స్మరణ చేసుకుంటూ ఉండాలి. గణపతి పూజ అవుతూ ఉన్నది. సో ఇప్పుడు మహాగణాధిపతయ నమః అనుకోండి. ఆదౌ నిర్విఘ్నేన పరిసమాప్త్యార్థే उत्तिष्ठन्तु पिशाचाः एते भूमिबालकाः एतेषां हृदयेन ब्रह्मकर्म समारभे। ओम पृथ्व्याः पृथ्वी मन्त्रस्य मेरुपृष्ठ ऋषिः कूर्मो देवतासु तलं छन्दः आसने विनियोगः अनन्तासनाय नमः। ओम प्रणवस्य परब्रह्म ऋषिः परमात्मदेवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। ओम भूः भुवः कं सुवः महां जनाः तपः। ओम सत्यम ओम दत्तवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम आपजोत्रापोऽमृतम् ब्रह्म भूर्भुवस्वरों शुभाभ्युदयार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे में रोहदक्षिणदिग्भागे श्रीशैलस्य प्रदेशे कृष्णा गोदावर्यो मध्यप्रदेशे समस्तदेवता ब्राह्मण हरिहर सन्निधौ अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे अस्मिन् वर्तमान व्यवहारिक चन्द्रमानेन श्री विश्वावसुनाम संवत्सरे दक्षिणायने हेमन्त ऋतौ मार्गशिरमासे कृष्णपक्षे त्रयोदश्यां तदुपर चतुर्दश्यां शुभवासरे शुभनक्षत्रे शुभकरणे एवं गुण विशेषेण विशिष्टायां शुभतिथौ। गणपतिं हवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्राह्मणस्पदानुशृण्वन्नोतिभिः श्रीरसाधनं स्वाहा। महागणाधिपतये नमः। ॐ गं गणपतये नमः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानये स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानये स्वाहा स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मे मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो दक्षिणामूर्तये ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यां मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो दक्षिणामूर्त ओम नमो भगवते दक्षिणामूर्तये मह्यं मेदं प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो दक्षिणामूर्तये ओम नमो भगवते दक्षिणामूर्तये ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो दक्षिणामूर्तये ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। स्वाहा। ओम शुद्ध ज्ञानिने स्वाहा। ओम गंगाधारिणे स्वाहा। ओम सर्वज्ञानिने स्वाहा। ओम योगनिधये स्वाहा। ओम तारकाय स्वाहा। ओम भक्तवत्सलाय स्वाहा। ओम भक्तवत्सलाय नमः स्वाहा। ओम ब्रह्मरूपिणे नमः स्वाहा। ओम जगद्व्यापिने नमः स्वाहा। ओम विष्णुमूर्तये नमः स्वाहा। ओम पुरांतकाय नमः स्वाहा। ओम उक्षावहाय स्वाहा। ओम पीतांबर विभूषणाय स्वाहा। ओम जगत्पतये स्वाहा। ओम विद्याधारिणे स्वाहा। ओम शुक्लधनवे नमः स्वाहा। ओम गणाधिपाय स्वाहा। ओम विद्यादायिने नमः स्वाहा। ओम शिशुमौलये नमः स्वाहा। ओम महास्वानाय नमः स्वाहा। ओम सामप्रियाय नमः स्वाहा। ओम सर्वदैवर्ण अस्कृताय नमः स्वाहा। ओम हस्तवाग्निधराय नमः स्वाहा। ओम श्रीमते नमः स्वाहा। ओम शंकराय नमः स्वाहा। ओम यज्ञनाथाय नमः स्वाहा। ओम क्रतुध्वंसिने नमः स्वाहा। ओम यज्ञभोक्त्रे नमः स्वाहा। ओम यमांतकाय नमः स्वाहा। ओम भक्तानुग्रहमूर्तये नमः स्वाहा। ओम भक्तसेव्याय नमः स्वाहा। ओम ध्वजाय नमः स्वाहा। ओम भस्मोद्धूलितः सर्वांगाय नमः स्वाहा। ओम अक्षमालाधराय नमः स्वाहा। ओम त्रयीमूर्तये नमः स्वाहा। ओम परस्मै ब्रह्मणे स्वाहा। ओम शांतरूपाय नमः स्वाहा। ओम महाज्ञानिने नमः स्वाहा। ओम सर्वलोक विभूषणाय नमः स्वाहा। ओम अर्धनारीश्वराय नमः स्वाहा। ओम सुरोत्तमाय नमः स्वाहा। ओम व्याख्यान देवाय नमः स्वाहा। ओम अग्निचंद्रार्क लोचनाय नमः स्वाहा। ओम जगत्पृष्ठे नमः स्वाहा। ओम त्रिलोचनाय नमः स्वाहा। ओम जगद्गुरवे नमः स्वाहा। ओम महानंदपराणाय नमः स्वाहा। ओम महावीराय नमः स्वाहा। ओम ज्ञानदैव ओम ज्ञानदेवैरलंकृताय नमः स्वाहा। ओम व्योम गंगा जल स्नाताय नमः स्वाहा। ओम सिद्ध संघर्षचिदाय नमः स्वाहा। ओम तत्वमूर्तये नमः स्वाहा। ओम महासारस्वतप्रदाय नमः स्वाहा। ओम व्योममूर्तये नमः स्वाहा। ओम भक्तरामिष्टकामप्रदाय नमः स्वाहा। ओम वीरमूर्तये नमः स्वाहा। ओम विरूपिणे नमः स्वाहा। ओम तेजोमूर्तये नमः स्वाहा। ओम वेद वेदांग तत्त्वज्ञाय नमः स्वाहा। ओम चतुष्षष्टिकलाधनिदाय नमः स्वाहा। ओम भावरोग भयध्वंसिने नमः स्वाहा। ओम भक्तनाम भयप्रदाय नमः स्वाहा। नीलग्रीवाय नमः स्वाहा। ललाटाक्षाय नमः स्वाहा। ओम ज्ञानाधाय नमः स्वाहा। ओम कामदाहनाय नमः। ओम तपस्विने नमः। ओम विष्णुवल्लभाय नमः। ब्रह्मचारिणे नमः। ओम संन्यासिने नमः। ओम गृहस्थाश्रमकारणाय नमः। ओम दाशान्तशमान्त विष्णुराय नमः नमः स्वाहा। ओम सत्वरूपाय निधाय निधाः। ओम योगपाठाभिरामाय नमः स्वाहा। ओम हीनाधारिणे नमः स्वाहा। विचेतनाय नमः स्वाहा। मंत्रप्रज्ञानुगचराय नमः स्वाहा। ओम मुद्रा पुस्तकधराय नमः स्वाहा। ओम रागाहिकाधिरोगाणां विहन्त्रे नमः स्वाहा। ओम सर्वेश्वराय नमः स्वाहा। मेधा दक्षिणामूर्तये नमः स्वाहा। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादशान्त गृहीत्वा पूर्णाहुतिमुहूर्त सुमुहूर्तोऽस्तु। पूर्णाहुतिकाले सूर्यादीनां नभानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। ओम श्री दक्षिणामूर्ति स्वामिने नमः स्वाहा। వేద మందిర్ వారి యొక్క ఆధ్వర్యంలో జరిగినటువంటి దక్షిణామూర్తి సంబంధించినటువంటి యొక్క హోమము అందరికీ సకల శుభాలను తెచ్చిపెట్టాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ శుభము.